प्रधानमंत्री अद्य जयपुर महाखेल समायोजनस्य प्रतिभागिभिः सह संवादं करिष्यति। महाखेले एतस्मिन् वर्षे कबड्डी इति खेल प्रतियोगितायां विशेषाकर्षणं दीयमानमस्ति। एषा प्रतियोगिता गतमासे राष्ट्रिय युव दिवसे आसीत् आरब्धा। G20 इति समूहवर्तिनः ऊर्जान्तरण कार्यसमूहस्य प्रथमं समुपवेशनम् अद्य प्रभृति बेंगलुरुनगरे ऊर्जान्तरण प्रौद्योगिक्याः न्यूनता, ऊर्जान्तरणार्थं धनलब्धिः, ऊर्जा सुरक्षा, आपूर्ति श्रृंखला विविधता, उद्योग निर्मिति जगति कार्बन पारदोत्सर्जने न्यूनता इति विषयाः अत्र चर्चिष्यन्ते। संयुक्त राज्य अमेरिका द्वारा कैरोलिना तटे संदिग्ध चीनीय वायुगोलकं पातितम्। वाशिंगटन इत्यतः उक्तं गतं यत् एतदस्मदीय सम्प्रभुतायाः स्पष्टम् उल्लङ्घनं नैव। चीनदेशेन तावत् एतत् गुप्तचरणपरं वायुगोलकं न इति निराकरणपरं वक्तव्यं स्वपक्षतः प्रकाशितम्। उक्तम् खेलो इंडिया इत्याख्य युवक्रीडासु हरियाणा महाराष्ट्रयोः मध्ये अधिकपदकसमर्दनपुरस्सरं तालिकायां शीर्षस्थानं प्राप्तुं प्रबलः संघर्षः। यः यावत् हरियाणा राज्यं 21 स्वर्णपदकैः सह शीर्षस्थाने विराजते। दूरदर्शने प्रस्तूयमानस्य स्वराज श्रृंखलायाः अद्यतने अंके प्रथम स्वतन्त्रता संग्रामस्य नायकस्य मंगल पाण्डेयस्य अथ बिन्दी तिवारी इत्यस्याः गाथा दर्शयिष्यते। पश्यन्तु दूरदर्शनस्य राष्ट्रियं प्रसारणम् अद्य प्रातः 9 वादने। अभिवादये, अहमस्मि नीतीश भारद्वाजः। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ वार्ताः विस्तरेण। प्रधानमंत्री नरेंद्र मोदी अद्य आभासीय माध्यमेन जयपुर महाखेल समायोजनस्य प्रतिभागिनः संबोधयिष्यति। जयपुर महाखेलस्य आयोजनं जयपुर ग्रामीणतः लोकसभा सदस्येन राज्यवर्धन सिंह राठौरेण 2017 वर्षात् जयपुरे क्रियमाणमस्ति। महाखेले एतस्मिन् वर्षे कबड्डी इति खेल प्रतियोगितायां विशेषाकर्षणं दीयमानमस्ति। एषा प्रतियोगिता गतमासे राष्ट्रिय युव दिवसे आरब्धा। आयोजने 50-चतुश्शताधिक ग्रामपञ्चायतानां नगरपालिकाभ्यः अपि च सर्वेभ्यः 8 विधानसभा क्षेत्रेभ्यः 400-600 क्रीडकाः भागग्रहणं कुर्वन्ति। एषः महाखेलः जयपुरस्य युवभ्यः स्वीय खेल प्रतिभा प्रदर्शनस्य अवसरः प्रददाति। G20 इति समूहवर्तिनः ऊर्जान्तरण कार्यसमूहस्य प्रथमं समुपवेशनम् अद्य प्रभृति बेंगलुरुनगरे आरभ्यते। एतत् त्रिदिवसीयं समुपवेशनं परश्वः 7 दिनाङ्कं यावत् अनुष्ठास्यते। समुपवेशने G20 इत्यस्य सदस्यदेशानाम् अथ अतिथिदेशानां च प्रतिनिधीनां सहभागिता भविष्यति। अत्र विश्वादिकोषः, एशियागत विकासकोषः, संयुक्त राष्ट्र विकास कार्यक्रमः, अन्ताराष्ट्रीयोर्जा संस्था, स्वच्छोर्जा मंत्रालयः, अन्ताराष्ट्रीय सौर संघटनम् इत्यादीनां प्रमुखाणाम् अन्ताराष्ट्रीय संघटनानां प्रतिनिधयः अपि उपस्थिताः भवेयुः। ऊर्जान्तरण प्रौद्योगिक्याः न्यूनता, ऊर्जान्तरणार्थं धनलब्धिः, ऊर्जा सुरक्षा, आपूर्ति श्रृंखला विविधता, उद्योग निर्मिति जगति कार्बन पदार्थोत्सर्जने न्यूनता, भविष्यत्कालिकस्य इंधनस्य च विषये अत्र समुपवेशने मुख्यतः चर्चा केन्द्रीकृता स्यात्। भारतम् अक्षयोर्जायाः निरन्तरं प्रचारं करोति इति ध्यानास्पदमेव। समुपवेशने तावत् उपस्थितैः प्रतिनिधिभिः कर्णाटकस्य समृद्ध सांस्कृतिक रिक्त जातस्य कलाभोजनादीनां च वैशिष्ट्यम् अनुभवितुमपि अवसरः प्राप्येरन्। G20 इत्यस्य वृत्तिकार्यसमूहस्य प्रथमम् उपवेशनं ह्यः सम्पन्नम्। जोधपुरनगरे त्रिदिवसीयस्य उपवेशनस्य समापनं समूहाध्यक्षेण किंवा उपवेशनसमायोजकेन भारतेन निर्धारीकृतस्य प्रमुखलक्ष्यत्रयस्य प्राप्त्या सह एव जातम्। एतानि त्रीणि लक्ष्याणि वैश्विककौशलस्य अनुपातोत्पाटः, विविधमञ्चगतार्थव्यवस्था, सामाजिक संरक्षणस्य, सामाजिक सुरक्षायाः च स्थायी वित्तपोषणं च।
त्रिदिवसीय समुपवेशने प्रतिजनं यावत् शक्तस्य स्थायित्वस्य सन्तुलितस्य अथ वृत्त्यवसरसंयुतस्य च विकासाय प्राप्तये नीतिनिर्माणसन्दर्भे विभिन्नसत्रेषु गहनविमर्शः जातः। अत्र शनिवासरस्य चर्चायाः मुख्यं केन्द्रं सामाजिकसुरक्षायाः स्थायिवित्तपोषणमासीत्। श्रमाजीविका मन्त्रालयस्य अन्तर्गतस्य कर्मचारी भविष्यनिधि संघटनस्य दलेन तावदत्र सविशेषं भारतप्रशासनद्वारा सामाजिकसुरक्षावर्धनं तत् सुदृढीकरणं च कार्यान्वितानाम् उपक्रमाणां योजनानां च विषये परिचयः कारितः। देशस्य विभिन्नेषु राज्येषु G20 कार्यसमूहस्य उपवेशन श्रृङ्खलायां गुजरातस्य कच्छ क्षेत्रीय धोर्दो स्थाने प्रथमं पर्यटनकार्यं समूहस्य उपवेशनं फेब्रुवरी मासस्य 7 दिनाङ्कतः 9 दिनाङ्कपर्यन्तम् आयोज्येत। सचिवस्तरस्य उपवेशनं हरितपर्यटनं, अङ्कीयकरणं, कौशलं च इत्यादिषु 5 प्राथमिकताक्षेत्रेषु केन्द्रीभूतं भविष्यति। अत्र उपवेशने G20 इत्यस्य सदस्यदेशानाम् अधिकारिणः, आमन्त्रितदेशानां प्रतिनिधयः, अनेकाः अन्ताराष्ट्रियसंस्थाः च उपस्थिताः भवेयुः। अद्य गुरु रविदासस्य जन्मदिवसः आचर्यते। सः भक्तिपूर्णः साधुः, महान् समाज परिष्कारकः च आसीत्। सः ईश्वरभक्त्यां समर्पितः सन् स्वसामाजिककर्तव्यस्य निर्वहणं बहु सुष्ठुतया अकरोत्। गुरु रविदासः जनान् अभेदेन परस्परं प्रेम्णः स्थातुम् उपदिष्टवान्। तथैव सः भक्तिमार्गम् अनुसृत्य गुरु रविदास नाम्ना प्रसिद्धः अभवत्। समाजः अद्यत्वे अपि तस्य उपदेशात् मार्गदर्शनं प्राप्नोति। राष्ट्रपतिपदासीना द्रौपदी मुर्मुः गुरु रविदास जयन्त्यवसरस्य पूर्वसन्ध्यायां देशवासिभ्यः शुभकामनां सन्दिष्टवती। राष्ट्रपतिः स्वसन्देशे उक्तवती यत् गुरु रविदासः महान् समाजपरिष्कर्ता, शान्तिप्रेम भ्रातृत्वस्य च दूतः आसीत्। राष्ट्रपतिः अवदत् यत् गुरु रविदासः जातिधर्माधारितभेदभावस्य समाप्त्या सह विपन्नजनानाम् उत्थानार्थं सततं कार्यं कृतवान्। राष्ट्रपतिः सर्वेभ्यः नागरिकेभ्यः गुरु रविदासस्य शिक्षां स्वीकृत्य जनकल्याणं प्रति गन्तुम् आह्वानं कृतवती। केन्द्रप्रशासनेन उच्चतमन्यायालयाय नूतनानां 5 न्यायाधीशानां नियुक्तये स्वीकृतिः प्रदत्ता। न्यायमन्त्रिणा किरण रिजिजू इत्यनेन राजस्थानोच्चतमन्यायालयस्य मुख्यन्यायाधीशः पंकज मित्तलः, पटना उच्चन्यायालयस्य मुख्यन्यायाधीशः संजय करोलः, मणिपुर उच्चन्यायालयस्य मुख्यन्यायाधीशः PV संजय कुमारः, पटना उच्चन्यायालयस्य न्यायाधीशः अहसानुद्दीन अमानुल्लाह अपि च इलाहाबादस्य उच्चन्यायालयस्य न्यायाधीशः मनोज मिश्रः इत्येषां शीर्षन्यायालयेन न्यायाधीशरूपेण पदोन्नतेः ट्वीट सन्देशमाध्यमेन घोषणा कृता। वित्तमन्त्री पदासीनया निर्मला सीतारामन् वर्यया मुम्बईनगरे उक्तं यत् गतवर्षेषु देशे सत्यपि प्रत्यक्षीकृते आह्वानसङ्कुले अर्थसङ्कल्पपत्रप्रस्तुतिक्रमे तत्र च राजकोषगता सुदृढता, सन्तुलितवृद्धिः अपि सुध्याता अस्ति। To the credit of the team, I will say that despite these challenging circumstances and also these difficult times, fiscal consolidation has been kept in mind and also serviced. Therefore, growth on one side, inclusive growth mainly, and fiscal consolidation, both have been well established in this budget, and therefore Mumbai should really be liking it. तया शनिवासरे तत्र हितधारकैः सह ऐषमः साधारणार्थसङ्कल्पपत्रप्रस्तुतिविषये संवादः कृतः। एतदुपवेशनं सम्बोधयन्ती सा अर्थव्यवस्थायां निरन्तरं वृद्धिः जायते इति प्रतिपादितवती। सा निरूपितवती यत् अस्मदीयप्रशासनस्य उत्तमनीतिकारणात् प्रतिनागरिकं यावत् लाभाः प्राप्यमाणाः सन्ति। We want to sustain that recovery, sustain that growth, which has kept India
at the good level of growing which no other country except for one has managed to reach. And the credit goes to the people of India for somehow absorbing all the little help which the government has come up with, either in the form of relief or in the form of a policy between 2020 and today. And that recovery momentum should not be lost, and therefore it was an express desire of the Prime Minister that the public capital expenditure should be kept up, and that is why it has reached double-digit 10 lakh crores. केन्द्रीय गृह सहकारिता मंत्री अमित शाह ह्यः मासाभ्यन्तरे एव स्वकीयां द्वितीयां झारखण्ड यात्रां सम्पादितवान्। गृहमन्त्री देवघरस्थितस्य प्रसिद्ध ज्योतिर्लिङ्गरूपेण ख्यातस्य वैद्यनाथमन्दिरस्य परिसरं सम्प्राप्य पूजनादिकम् अपि अनुष्ठितवान्। एतदतिरिक्तं जस्सीडीह मार्गे निर्मीयमाणस्य इफ्को संस्थायाः विशेषस्य उर्वरक उत्पादनसंयन्त्रस्य शिलान्यासमपि अमित शाहः कृतवान्। आगामी वर्षे विधानसभा लोकसभा निर्वाचनकारणात् विजयसङ्कल्प जनसभायां विपक्षिदलेषु वाक्शूलैः प्रहरन् केन्द्रीयमन्त्री निर्धनवञ्चित जनजातीयानां समुदायानां कृते मोदीप्रशासनस्य प्राथमिकताः पुनः स्थापितवान्। तेन प्रसङ्गे उक्तं यद् अत एव अद्यत्वे राष्ट्राध्यक्षा अपि जनजातीयवर्गतः एव अस्ति। केन्द्रीयमन्त्रिणा भाजपानेत्रा च अमितशाहेन झारखण्डस्य सम्प्रतिके झामुमो कांग्रेस प्रशासने भ्रष्टाचारस्य मतसंग्रहपरायाः राजनीतेः प्रवर्धनस्य च आरोपाः विहिताः। ततः तेन उक्तं यत् केन्द्रगतं नाम मोदीप्रशासनगतं नेतृत्वं संथालक्षेत्रस्य विकासाय सर्वथा तत्परमेव। संयुक्तराज्य अमेरिका द्वारा कैरोलिना तटे संदिग्ध चीनीय वायुगोलकं पातितम्। वाशिंग्टन इत्यतः उक्तं यत् एतद् अस्मदीय सम्प्रभुतायाः स्पष्टम् उल्लङ्घनमेव। चीनदेशेन तावत् एतत् गुप्तचरपरं वायुगोलकं न इति निराकरणपरं वक्तव्यं स्वपक्षतः प्रकाशितम्। उक्तं यत् एतेन जलवायुसम्बन्धम् अनुसन्धानम् आचर्यमाणम् इति। खेलो इंडिया इत्याख्ये युवक्रीडासु हरियाणा महाराष्ट्रयोः मध्ये अधिकपदक समर्जनपुरस्सरं तालिकायां शीर्षस्थानं प्राप्तुं प्रबलः संघर्षः जायते। ह्यः यावत् हरियाणा राज्यं 21 स्वर्णपदकैः सह शीर्षस्थाने विराजते। प्रियांसो दर्शकाः, अस्माकं साप्ताहिककार्यक्रमस्य वार्तावल्याः नूतनाङ्कस्य पुनः प्रसारणमद्य वार्ताप्रसारणात् पश्चादेव भविष्यति इति न विस्मरन्तु। एतत् वार्तासंस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।